वैकुण्ठवर्धितबलोदभवत्प्रसादाद् अम्बोजयोनिरसृजत् किल जीवदेहान् स्तास्नूनि भूरुहमयानि तथा तिरश्चां जातिर्मनुष्यनिवहानपि देवभेदान् मिथ्याग्रहास्मिमतिरागविकोपभीतिः अज्ञानवृत्तिमिति पञ्चविधां ससृष्ट्वा उद्दामतामसपदार्थविदानदूनः तेने त्वदीयचरणस्मरणं विशुद्ध्यै तावत् ससर्ज मनसा सनकं सनन्तं भूयः सनातनमुनिं च सनत्कुमारं ते सृष्टिकर्मणि तु तेन नियुज्यमानास्त्वत्पादभक्तिरसिका जगृह्णवाणीं तावत् प्रकोपमुदितं प्रतिरुन्धतोऽस्य भ्रूमध्यतो जनिमृढो भवदेकदेशः नामानि मे कुरु पदानि च विरिञ्चेत्यादौ रुरोद किल तेन स रुद्रनामा एकादशाह्वयतया च विभिन्नरूपं रुद्रं विधाय दयिता वनिताश्च दत्त्वा तावन्त्यदत्त च पदानि भवत्प्रणुन्नः प्राह प्रजाविरचनाय च सादरं तं रुद्राभिसृष्टभयदाकृतिरुद्रसङ्गसम्पूर्यमाण भुवनत्रयभीतचेताः मामा प्रजासृजतपश्चरमङ्गलायेत्याचष्टतं कमलभूर्भवदीरितात्मा तस्यातसर्गरसिकस्य मरीचिरत्रिः तत्राङ्गिरा क्रतुमुनिः पुलहः पुलस्त्यः अङ्गादजायत भृगुश्च वसिष्ठदक्षौ श्रीनारदश्च भगवन् भवदङ्घ्रिदासः धर्मादिकानभिसृजन्नत कर्दमं च वाणीं विदाय विधिरङ्गजसङ्कुलोऽभूत् त्वद्बोधितैः सनकदक्षमुखैस्तनूजैः उद्बोधितश्च विररामतमो विमुञ्चन् वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन् निजाननगणाश्चतुराननोऽसौ पुत्रेषु तेषु विनिधाय ससर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् जानन्नुपायमथ देहमजो विभज्य स्त्रीपुंसभावमभजन्मनु तद्वधूभ्यां ताभ्यां च मानुषकुलानि निवर्धयन् स्वं गोविन्दमारुतपुरेश निरुन्धिरोगान् श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द आनन्दचिन्मयने शरणं श्रीचोट्टानिकर भगवती अम्मये शरणं। नारायण अखिल गुरो भगवन् नमस्ते।